देव्यै वाणादेव्यै शिवायै सततं नमः नमः प्रतिष्ठ्यै भद्रायै ज्ञाता प्रणतास्मतां रौद्रायै नमोदीर्यायै गौर्यै भार्यै नमो नमः जस्नायै जन्मरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणदाविभ्यै शिभ्यै पूर्वो नमो नमः नैऋत्यै भूताङ्गलक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै तारायै सर्वकारिण्यै शास्त्र्यै तथैव कृष्णायै धूम्रायै सत्यादेवी सर्वभूतेषु माधुरीरूपेण भासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण भासिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां च अधिदेशु या भूतेषु सततस्यै व्यक्तिदेव्यै नमो नमः स्थितिरूपेण या कृष्णम् एतद्व्यक्त्यस्थिता यगत् नमस्तस्यै नमस्तस्यै नमस्तस्यै।